करातमोदकं सदा विमुक्तिसाधकं कलातरावतं सदं विलासिलोकदर्शकं करातमोदकं सदा विमुक्तिसाधकं कलातरावतं सदं विलासिलोकदर्शकं करातमोदकं सदा विमुक्तिसाधकं कलातरावतं सदं नायकं विनाशिदेवदैत्यकं नराशुभाशुनाशकं नमामि तं विनायकं नायकैकनायकं विनाशिदेवदैत्यकं नराशुभाशुनाशकं नमामि तं विनायकं नायकैकनायकं विनाशिदेवदैत्यकं नराशुभाशुनाशकं नमामि तं सर्वस्तलोकशङ्करं निरस्तदैत्यपुञ्जरं तरेतरोदरं वरं वरे भवत्रमक्षरं समस्तलोकशङ्करं निरस्तदैत्यपुञ्जरं तरेतरोदरं वरं वरे भवत्रमक्षरं समस्तलोकशङ्करं निरस्तदैत्यपुञ्जरं तरेतरोदरं वरं वरे भवत्रमक्षरं आकरं यशस्करं मनस्करं नमस्कृतं नमस्कृतं विनाश्वरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्कृतं विनाश्वरं नमस्कृतं विनाश्वरं graceful and delightful performance. 8, 4, 5, 8, 9, 10. Now 130%. 4, 8, 4, 5, 6, 7, 8, 9, 10. Now 10, 3, 4, 5, 6. 2 step back.
Hello.